जय गजानन नमो गजानन गुरु गजानन नमो गजानन अथ अथर्वशीर्ष ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्यमाक्षर्भिः जत्राः स्थिररङ्गस्तनुवासस्तनूभिः वशैव देवहितं यदायु स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षरो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपुश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरतात् सर्वतो मा पाहि पाहि सन्मन्तात् तं वाङ्मच्छे चिन्मयाः तं ब्रह्माण्वच्चय ब्रह्ममयाः तं सच्चिदानन्दतेजोऽसि तं प्रत्यक्षब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं ततो जायते सर्वजगदिदं तत्त्वतिष्ठति सर्वजगदिदं त्वयि लम्येषति सर्वजगदिदं त्वयि प्रतेति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं अवस्थात्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः तं योगिनो ध्यायन्ति नित्यं तं ब्रह्मा त्वं विष्णु त्वं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यमस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्सु स्वरों गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारा परतरम् अल्लेदुसीतं तारेण रुद्धम् एतत्त्वमनुस्वरूपम् गकारापूर्वरूपम् अकारो मध्यम रूपम् अनुस्वारपश्चान्तरूपम् बिन्दूतरूपम् नादसन्धानम् सहितासन्धिः सैषा गणेशविद्या गणकऋषिः विद्रुतगायति छन्दा गणपति देवता ॐ गणपते नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशपाङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तां रक्तपुष्पे सुभजितं भक्तानुकम्पिनं देवं जगत्कारमच्युतम् आविर्भूतं च सृष्टादौ प्रकृते पुरुषात् परम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशाय शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्वशीर्षयोदिते स ब्रह्म भूयाय कल्पते सर्वविघ्नै बाध्यते स सर्वत्र सुखमेधते स महापापात् प्रमुच्यते। सायं धियानो दिवसं कृतं पापं नाशयति प्रातं धियानो रात्रि कृतं पापं नाशयति। सायाप्रता प्रयोजनो अपापो भवति सर्वत्र दानीयोपविघ्नो भवति। धर्मार्थकाममोक्षं स विन्दति इदम् अथर्वशीर्षशिष्याय देयम्। ओ यदि मोहादास्यति स पापीया न भवति। शस्त्रवर्तनावद्यं यं कामजितेति तं मनेन साधयेत्। अनेन गणपतिभिः सञ्चन्ति स वाग्मी भवति। चतुर्थ्यामनश्नन जपति स विद्यावान् भवति। इत्थत्यवर्णवाक्यं ब्रह्माद्यावरणं विद्यान्न विवेति कदाचनेति। यो दुर्वाक्कुर्वति स वैष्णवोपमो भवति। यो लाजति स यशोवान् भवति स मेधावान् भवति। यो मोदकशस्त्रेण यजति स वाञ्छितफलमाप्नोति। यस्याजीर्भिर्भयद्भिर्यति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सुरवर्चस्व भवति। सूर्यग्रहे महानद्यां प्रतिमा सन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महाप्रत्ययात् प्रमुच्यते महादोषात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेदयितुमुचिता। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्यमास्भिर्जत्राः स्थिरङ्गवास्तस्तनूभिः। वश्येम देवी गीतं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः। स्वस्ति नस्ताक्षरो वरिष्ठनेमिः। स्वस्ति नो बृहस्पति धातु। ॐ शान्ति शान्ति शान्ति। गण गण गणात् भवते। जय गजानन।